नमो नमः। विद्या ददाति विनयं विनयद्याति पात्रतां पात्रत्वात्तरमाप्नोति धनात् धर्मं ततः सुखम्। अर्थः विद्या नराय विनयगुणं ददाति तेन सह नरः अर्हतां प्राप्नोति ततः धनं प्राप्नोति धनेन धर्मकार्याणि कृत्वा सः पुण्यं प्राप्नोति। It means knowledge makes one humble, humanity begets worthiness. Worthiness creates wealth and enrichment. Enrichment leads to right conduct, and right conduct brings contentment. बहुशः धन्यवादाः। शिवाच सुन्दरा च भवतु ते जीवन यात्रा।